श्री आञ्जनेयनवरत्नमालस्तोत्रम् ततो रावणनीताय सीताय शत्रुकर्सनः एष पदमेन्विष्टम् चारणाचरिते पदिः यस्वत्वेतानि चत्वारि वानरेन्द्रयधातवः स्मृतिर्मतिर्धृतिर्द्राक्षम् सकर्मसु न सीदती अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजाय नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुत्कणेभ्यः प्रियान्न सम्भवे दुःखम् अप्रियाधधिकम् भयम् ताभ्याम् वियुज्यन्ते नमस्तेषाम् महात्माना रामः कमलपत्राक्ष सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे जयत्यति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ताम् यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्वित्वं सीतो भव ह निवृत्तवनवासं तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायम् क्षिप्रम् द्रक्षसि राघवम् क्षिप्रं द्रक्षसि राघवम् क्षिप्रं द्रक्षसिराघवम् श्री आञ्जनेयनवरत्नमालस्तोत्रं सम्पू